दशकं तोण्णत्येज त्रैकुण्याद्भिन्नरूपं भवति हि भुवने मत्योद्धमं यत् ज्ञानं श्रद्धा च कर्ता बलदभिसुखं कर्म साकारभेताः यदिह पुनः त्वत्परं तत्तु सर्वं हुर्नैर्पुण्यनिष्ठं तदनुभजनतो मङ्क्षुसिद्धो भवेयं त्वय्येव न्यस्तसिद्धः सुखमयि विचरन् सर्वश्रेष्ठास्त्वदर्तं त्वद्भक्तैः सेव्यमानानभि सरितसरान् आश्रयन् पुण्यदेशान् दस्यौ विप्रेमृकादिष्वपि च सममधिः मुच्यमानावमान स्पर्तासूयादिदोषः सततमकिल भूदेषु सम्भूजये त्वां त्वद्भावो यावदेषु स्फुरदिनविशतं तावदेवं शुभास्तिम् कुर्वन्नैकात्म्यबोधे जडिति विहसदि त्वन्मयोहं सरेयं त्वद्धर्मस्यास्य धावत् किमपि न भगवन् प्रस्तुतस्य प्रणासः तस्मात् सर्वात्मनैव प्रदिशमविभो भक्तिमार्गं मनोजं तं सैनं भक्तियोगम् त्रिटयितुमयि मे साध्यमारोग्यमायुः दिष्ट्या तत्राभिसेव्यं तव चरणमवो वेषजायेव दुःखं यो पूर्वं योगिपूर्वं गणकनिगदिदत्वादशाप्त्याैः सेवित्वा वत्सरं त्वां तव पडनिवहैः ावयामास मृत्युम् मार्कण्डे यच्चिरायुः स खलु पुनरभि त्वत्परः पुष्पवत्रा निन्ये षट्तुमन्वन्धराणि सुरयुवधिमरुन्मन्मदैर्मोगयिष्यन् योगोष्मप्लुष्यमाणैः अनुपूर्णरसगत्वज्जनं निर्जयेत्खः प्रीत्या नारायणाज्ञः त्वमदनरसकः प्राप्तवानस्य पार्श्वं दुष्ट्या दुष्टूयमानः स तु द्रष्टुं मायां त्वदीयां किल पुनरवृणोद्भक्तिदृप्तां धरात्म मायादुःखान् बिञ्जः तथभिमृहयते नूनमाच्चर्यहेतोः यादे त्वय्यासु वादाकुलजलदकलत्तोयपूर्णाधिकोर्नत् र्णोरासिमग्ने जगदिशतु जले सप्रमन्वर्षकोटिः धेन प्रैसिष्ठदूरे वडदलशयनं कञ्जिदाच्छर्यबालं त्वामेव श्यामलाङ्गं पादाङ्गुलीकम् दृष्ट्वा त्वां मृष्टरोमा त्वरिदमभिगतः प्रष्टु मुनीन्द्रः श्वासेनां दर्निविष्टः पुनरिह सकलं दृष्टवान्विष्टभौखं भोयोविश्वासबादैः बहिरनुपदितो वीक्षिदस्तत्कडक्षैः मोदाश्लेष्टुकामः त्वयिभिः तदनौ स्वाश्रमे प्राक्वदासीत् गौर्यासातं तदग्रे पुरपि ददगदः त्वत्प्रियप्रेक्षणार्ति सिद्धा निवास्य दत्त्वा स्वयमयमजरा मृत्युदादीन् कदोऽभूत् एवं त्वत्सेवयैव वा स्मररिपुरभि स प्रीयते येन तस्मात् मूर्तिर्त्रैयात्मकस्त्वं ननु सकल नियन्देदि सोऽव्यक्तमासीन् त्रयं सेस्मिन् सत्यलोके वितिहरिपुरभिन्मन्दिरानुत्वमू त्वम् देव्योऽप्यूर्त्वं तु मायाविहृदिविरहितो पादिवैकुण्ठलोकः तत्र त्वं कारणां वश्यति वशुभकुले सुप्तसत्त्वैगरूबि सच्चिद्ब्रह्मात्मयात्मा भवनपुरपदे पाहि मां सर्वरोगात् नारायणगिलगुरो भगवन् नमस्ते